अथ षड्विंशोऽध्यायः। मिथुनराशेः आर्द्रानक्षत्रस्य तृतीयचरणम्। शिव उवाच अवन्ती नगरी नाम्ना ततः क्रोशद्वयोपरि अग्निकोणे महादेवी मङ्गलं नाम वै पुरम्। तस्मिन् ग्रामे वसत्येको ब्राह्मणो द्यूततत्परः मद्यपानरतो नित्यं चौरविद्यासु तत्परः परस्त्रीलम्पटो देवी वेश्यायां निरतः सदा प्रत्यहं स च भो देवी द्विजरूपो नराधमः चौरत्वाद् द्रव्यमुत्पाद्य नैव दानं समाचरेत्। एवं बहुधनं जातं तस्य मृत्युर्बभूवः नरके पातयामास यमदूतो यमाज्ञया। सप्ततिर्वै सहस्राणि रौरवे परिपच्यते महाकष्टं लभे देवी सूचीमुख कृम्यादिभिः। पुनः कर्मवशा देवी नरका निर्गतो यदा बिडालकाकयोनिं च तदा प्राप्तो द्वयं हि च योनिद्वयफलं भुक्तं मानुषत्वं ततो लभत् मध्यदेशे वरारोहे ततः पीडामहत्यपि वंशच्छेदो भवेत् देवी पूर्वकर्म विपाकतः तस्योपरि विशालाक्षी शान्तिं शृणु वरानने। गायत्री जातवेदाभ्यां त्रयम्बकेन यथा विधि जपं वै कारयामास हवनं तर्पणं तथा लक्षत्रयं जपे देवी पूर्वपापविशुद्धये ततो वै पूजये देवी तुलसीं विष्णुरूपिणीं। पूजये द्विविधैश्चानैः धूपनैवेद्यदीपकैः भूमिदानं ततो देवी यथाशक्तिं प्रदापयेत्। एवं कृते महादेवी सर्वरोगक्षयो भवेत् पुत्रश्च जायते देवी वन्ध्या त्वं च प्रणश्यति इति षड्विंशोऽध्यायः।